श्रीपरमात्मने नमः गुरुवायुपुराधीशं विष्णुं नारायणं हरिं वासुदेवं जगन्नाथं कृष्णं वन्दे जगद्गुरुं हरिः ओं श्रीगुरुभ्यो नमः हरिः ओं श्रीमन्नारायणीयमुद्वितीयस्कन्दपरिच्छेदमु एडवदशकमु हिरण्यगर्भोत्पत्ति एवं जगद्रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं यं शंसन्ति त्रैलोक्यजीवात्मकम् यो भूत्स्फीतरजो विकारविकसन्नासि सृक्षारसः सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयम् बोधम् खल्वनवाप्यविश्वविषयम् चिन्ताकुलस्तस्थिवान् तावत्त्वम् जगताम् पते तपतपे त्येवं हि वै हायसी वाणी हा मे नमशिश्रवश्रुतिसुखाम् कुर्वंस्तपः प्रेरणाम् कोऽसौ मामवदत् पुमानिति जला पूर्णे जगन्मण्डले दिक्षोद्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यत दिव्यम् वर्षसहस्रमात्रतपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयम् वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकक्रोधविमोहसाध्वसमुखा भावास्तु दूरम् गताः सान्द्रानन्दझरी च यत्र परमज्योतिःप्रकाशात्मके तत्ते धामविभावितं विजयते वैकुंठरूपं विभो यस्मिन्नाम चतुर्भुजा हरिमणि श्यामा वदातद्विषो नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्तथाविधोन्नतपदा दीव्यन्ति दिव्या जनाः तत्ते सर्वशमलम् वैकुण्ठरूपं जयेत् दिव्यवधूजनैरभिवृता विद्युल्लता तुल्यया गात्रलतया विद्योतिता शान्तरा त्पादाम्बुजसौरभैककुतुकाल्लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीयदिव्यविभवम् तत्ते पदं देहि मे तत्रैवम् प्रतिदर्शिते निजपदे रत्नासनाध्यासितम् भास्वत्कोटिलसत्किरीटकटकाद्याकल्पदी प्राकृति श्रीवत्साङ्कितमात्तकौस्थुभमणिच्छायारुणं कारणम् विश्वेषां तव रूपमैक्षतविधिस्तत्ते वि भातु मे चक्रेण चक्रम् दिशाम् आवृण्वानमुदारमन्दहसि तस्यन्दप्रसन्नाननम् राजत्कम्बुगदारिपङ्कजधर श्रीमद्भुजामण्डलम् द्रष्टुस्तुष्टिकरम् वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा सम्भृतसम्भ्रमः कमलभूस्त्वत्पादपाथोरुहे हर्षावेशवशं वदो निपतितः प्रीत्या कृतार्थीभवन् जानास्येवमनीषितं मम विभो ज्ञानम् तदा द्वैताद्वैतभवत्स्वरूपपरमित्याचष्ट तम् त्वाम् भजे आताम्रे चरणे विनम्रमथतम् हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिर्बन्धोऽपि सञ्जायते ्याभाष्यगिरम् प्रतोष्य नितराम् तच्चित्तगूढस्वयम् सृष्टौ तम् समुदैरयः स भगवन् उल्लासयोल्लाघताम् श्रीहरये नमः